अनुकम्पाय हिताय सुखाय देवमनुषानम् देशेथ भित्त वेदमम् आदिकल्याणम् मध्ये कल्याणम् पर्यसान साथम् संयञ्जनम् केवल परिशुद्धम् ब्रह्मचर्यम् प्रकाशेथ सर्वपापः स अकरणम् कुशलस्य उपसम्पदात् सचित्पर्योदपनम् एतम् बुद्धानशासनम् धर्मम् चरे सुचरितं नुश्चरितं चरे धम्मचारी सुखम् सेति अस्मिन् लोके परम् वित न तावता धर्मधरो यावता बहुभासति यो च अम्पम्पि सुत्वा न धर्मम् कार्येण पश्यति सवेधर्मधरो भोति यो धर्मम् न

ततियं कि बुद्धं शरणं गच्छामि ततियं विधम्मं शरणं